उपस्थिताः सज्जनाः मम प्रणामाः। अद्य अहं भवद्भ्यः नवरात्रिमहोत्सवस्य विषये सम्यक् प्रस्तुतुम् इच्छामि। नवरात्रि भारतवर्षस्य अतीव महत्त्वपूर्णपर्वः अस्ति। पर्वस्य अर्थः नव अहानि यत्र भगवत्याः पूजनं क्रियते। अस्मिन् उत्सवे भगवती दुर्गा, लक्ष्मी, सरस्वती च त्रिविद्याशक्तिरूपेण पूज्यन्ते। नवरात्रि प्रथम त्रिविधेषु मातृः दुर्गायाः पूजनं क्रियते। या शक्तिरूपा दानवनाशिनी च अस्ति। ततः परं त्रिविधेषु मातृः लक्ष्म्याः पूजनं भवन्ति। या धर्म अर्थः ऐश्वर्यसमृद्धिदायिनी अस्ति। अन्तिमेषु त्रिविधेषु मातृः सरस्वत्याः पूजनं क्रियते। या व्यक्ति विद्या ज्ञानं च ददाति। दशमे दिने विजयादशमी इति महोत्सवः आचर्यते, यस्य महत्त्वं विजयस्य धर्मस्य च प्रतीकम् अस्ति। भारते नवरात्रेण केवल धार्मिक भावना अपितु सांस्कृतिक आनन्दः अपि दृश्यते। भारतप्रदेशे रासगरबा, महाराष्ट्रे घटस्थापनं, बङ्गाले दुर्गापूजा इत्यादयः परम्पराः विशेषं शोभां वर्धयन्ति। अस्मिन् पर्वे एकः महान् सन्देशः अपि अस्ति। सत्यमेव जयते, असत्यं कदापि न। दुर्गादेवी असुरान् नित्यः धर्मस्य संरक्षणं कृतवती। अतः अस्मानपि दुष्टवृत्तेः परित्यागः कृत्वा सदाचारस्य सत्यस्य च पालनं करणीयम्। अतः वयं सर्वे नवरात्रे न केवलं नृत्यगीतेन आनन्दं प्राप्नुयाम, किन्तु भगवत्याः चरणकमलयोः भक्तिश्रद्धा च स्थापयितुम् आवश्यकम् इत्युक्त्वा भगवत्याः चरणकमलयोः प्रणम्य विरामि। धन्यवादः।